अथ कनकधारास्तोत्रम् अङ्गो हरेफुलकभूषणमाश्रयन्ती भृङ्गाङ्गनेव मुकुलाभरणन्तमालम् अङ्गीकृता लीलविभूतिरपाङ्गलीला मङ्गल्य दास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधती वदने मुरारे प्रेमत्रपाप्रणिहितानि गतागतानि मालादृशो मोत्पलेया, सा मे श्रियं दिशतु सागरसम्भवाया विश्वामरेन्द्रपदविभ्रमदानदक्ष आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निशीदतु मयि क्षणमीक्षणार्दम् इन्दिवरोदरसहोदरमिन्दिराया आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आके करस्थितकणिनिकपक्षमनेत्रम् भूते भवेन्मम भुजङ्गशयाङ्गनाया बावन्तरे मधुजितश्रितकौस्तुभेया हारावलीव हरिनीलमयि विभाते कामप्रदा भगवतो भगवतोऽपि कटाक्षमाला कल्याणमावहसु मे कमलालया कलाकालाम्बुदालि ललितो रसिकैटभारे धाराधरे स्फुरति या तडिगणेव मातुः समस्तजगता मनीयमूर्तिर्भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः खलु यत् माङ्गल्यभाजिमधुमातिनिमन्मथेन मय्यापते तदिह मन्यरमीक्षणार्थं मन्दालसञ्चमकरालय कन्यकाया दधादयानुपवनो द्रविणाम्बुधाराम् अस्मिन् किञ्चन अस्मिन्न किञ्चन विहङ्गशिशो विषण् दुष्कर्मधर्ममपनीयचिराय दूरम् नारायणप्रणयिन् नारायणप्रणयिनि नयनाम्बुवाः इष्टाविशिष्टमतयोऽपि यया दृष्ट्या त्रिविष्टपपदं सुलभल्लभन्ते दृष्टिप्रवृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृशिष्टमम पुष्करविष्टरायाः गी गीर्देववे गीर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोस्तु, नमोस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालिकनिकाकलिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोस्तु सोमामृतसोदरायै नमोस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि तद्वन्दनातिदुरिताहरणोद्यतानि मामेव मातर्निशङ्कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसै स त्वां मुरारिहृदयेश्वरीं भजेह सरसिजनिलये सरोजहस्ते धवलतरांशुकगन्धमाल्यचोभे भगवति हरिवल्लभे मनोनेत्रिभुवनभूतिकरि प्रसीदमयम्